Shri Gurubhyo Namaha. Shri Matre Namaha. Welcome to Veda Janani. Devi Mahatmyam Pradanika Rahasyam. राजोवाच भगवन्नवतारा मे चण्डिकायास्त्वयोधिताः एतेषां प्रकृतिं ब्रह्मन् प्रधानो वक्तुमर्हसि। आराध्ययन्मया देव्या स्वरूपं येन च द्विज विधिना ब्रूहि सकलै यथावत् प्रणतस्य मे। ऋषिरुवाच इदं रहस्यं परममनाख्येयं प्रचक्षते भक्तोऽसीति न मे किञ्चित् तवावाच्यन्नराधिप। सर्वस्याद्या महालक्ष्मीस्त्रिगुणा परमेश्वरी लक्ष्या लक्ष्यस्वरूपा सा व्याप्य कृत्स्नौ व्यवस्थिता। मातुलुङ्गं पाणपात्रं च बिभ्रति नागल्लिङ्गं च योनिं च बिभ्रति नृपमूर्धनि। तप्तकाञ्चनवर्णाभा तप्तकाञ्चनभूषणा शून्यं तदखिलं स्वेन पूरयामास तेजसा। शून्यं तदखिलं लोकौ विलोक्य परमेश्वरी बभार परमं रूपं तमसा केवलेन हि। सा भिन्नाञ्जनसङ्काशा दंष्ट्राङ्कितवरानना विशाललोचना नारी बभूव तनुमध्यमा। खड्गपात्रशिरःकेटैरलङ्कृतचतुर्भुजा कबन्धहारं शिरसा बिभ्राणा हि शिरस्रजम्। सा प्रोवाच महालक्ष्मीं तामसी प्रमदोत्तमा नाम कर्म च मे मातर्देहि तुभ्यं नमो नमः। तां प्रोवाच महालक्ष्मीस्तामसीं प्रमदोत्तमां ददामि तव नामानि यानि कर्माणि तानि ते। महामाया महाकाली महामारी क्षुधा तृषा निद्रा तृष्णा चैकवीरा कालरात्रिर्दुरत्यया। इमानि तव नामानि प्रतिपाद्यानि कर्मभिः एभिः कर्माणि ते ज्ञात्वा योधीतेशोऽश्नुते सुखम्। तामित्युक्त्वा महालक्ष्मी स्वरूपममरं नृप सत्त्वाख्येनादिशुद्धेन गुणेनेन्दुप्रभं ददौ। अक्षमालाङ्कुशधरा वीणा पुस्तकधारिणी सा बभूव वरा नारी नामान्यस्यैव सा ददौ। महाविद्या महावाणी भारती वाक्सरस्वती आर्या ब्राह्मी कामधेनुर्वेदगर्भा सुरेश्वरी। अथोवाच महालक्ष्मीर्महाकालीं सरस्वतीं युवां जनयतां देव्यौ मिथुने स्वानुरूपतः। इत्युक्त्वा ते महालक्ष्मी ससर्ज मिथुनं स्वयं हिरण्यगर्भौ रुचिरौ स्त्री पुंसौ कमलासनौ। ब्रह्मौ विदे विरिञ्चेति धातरित्याह तन्नरम्। श्रीः पद्मे कमले लक्ष्मीत्याह माता च तां स्त्रियम्। महाकाली भारती च मिथुने सृजतः सह एतयोरपि रूपाणि नामानि च वदामि ते। नीलकण्ठं रक्तबाहुं श्वेताङ्गं चन्द्रशेखरम् जनयामास पुरुषं महाकाली सितां स्त्रियम्। स रुद्रः शङ्करस्तानुकपर्दी च त्रिलोचनः त्रयी विद्या कामधेनुः सा स्त्री भाषाक्षरा स्वरा। सरस्वती स्त्रियं गौरीं कृष्णं च पुरुषं नृप जनयामास नामानि तयोरपि वदामि ते। विष्णुः कृष्णो हृषीकेशो वासुदेवो जनार्दनः उमा गौरी सती चण्डी सुन्दरी सुभगा शिवा। एवं युवतयः सद्यः पुरुषत्वं प्रपेदिरे। चक्षुष्मन्तोऽनुपश्यन्ति नेत्रे तद्विदो जनाः। ब्रह्मणे प्रददौ पत्नीं महालक्ष्मीर्नृपत्रयीम्। रुद्राय गौरीं वरदां वासुदेवाय च श्रियम्। स्वरया सह सम्भूय विरुञ्ज्योण्डमजीजनत्। बिभेद भगवान् रुद्रस्तद्गौर्या सह वीर्यवान्। अण्डमध्ये प्रधानादिकार्यजातमभून्नृप। महाभूतात्मकं सर्वं जगत्स्थावरजङ्गमम्। पुपोष पालयामास तल्लक्ष्म्या सह केशवः। सञ्जहार जगत्सर्वं सह गौर्या महेश्वरः। महालक्ष्मीर्महाराज सर्वसत्त्वमयीश्वरी। निराकारा च साकारा सैव नानाभिधानभृत्। नामान्तरै निरूप्यैषा नाम्ना नान्येन कुत्रचित्। ह्रीं ॐ इति प्राधानिकरहस्यं सम्पूर्णम्। I request you to subscribe to Veda Janani and hit a like and share with your family and friends.